ईशं गणेशं गलनीलवर्णं गवेन्द्राधिरूढं गुणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानी कलत्रं भजे पञ्चवक्त्रं भवानी कलत्रं भजे पञ्चवक्त्रम्। सर्वेभ्यो नमो नमः। मम नाम मीनकेतन महान्तो। मम अनुक्रमाङ्कः भवति 98। मम मार्गदर्शकः भवति डॉक्टर अखिलेश पांडे महोदयः। अहं केन्द्रीय संस्कृत विश्वविद्यालय श्री रणवीर परिसरे शिक्षाशास्त्री विभागस्य प्रथम वर्षे पठामि। अस्माकं शिक्षाशास्त्री प्रथम वर्षस्य द्वितीय सत्रार्धे पञ्चपत्राणि सन्ति। तेषु पञ्चपत्रेषु प्रथम पत्र भवति समसामयिक भारतं शिक्षा च। अस्य पत्रस्य प्रथम अन्विति अंतर्गतं वैदिक शिक्षा विषये अधुना अहं किञ्चित् उपस्थापना करोमि। वैदिक कालस्य समय भवति 1500तः 600 पर्यन्तं। वैदिक कालस्य भागद्वयं वर्तते, ऋग्वैदिक काल, उत्तरवैदिक कालः। अधुना वैदिक शिक्षा किं तद् विषये वयं ज्ञास्यामः। वैदिक शिक्षा विविधाः ऐतिहासिकाणां मते सिन्धु सभ्यताः अवसानम् अनन्तरं वैदिक युगस्य आरम्भः अभवत्। वैदिक युगस्य निर्माताः आर्याः आसन्। तेषां धर्मग्रन्थः वेदः आसीत्। वैदिक युगस्य शिक्षा वैदिक धर्मः तथा दर्शनद्वारा एव परिपूर्णः आसीत्। वैदिक शिक्षा आध्यात्मिकता उपरि पर्यवेसितः आसीत्। प्राचीन भारतीय शिक्षा वेदात् एव आगताः कारण वैदिककालीन शिक्षा भागद्वयेन विभक्तः वर्तते, वस्तुवादी शिक्षा, आध्यात्मिक शिक्षा च। वस्तुवादी शिक्षा सामाजिक दृष्ट्या एवं च आध्यात्मिक शिक्षा मोक्ष प्राप्ति निमित्तम्। वैदिक युगे आध्यात्मिक शिक्षा उपरि अधिक गुरुत्वः ददन्ति स्म। अतः विद्यार्थी सांसारिक तथा वाणिज्यिक ज्ञानेन सह ईश्वर प्राप्ति निमित्तं अपि प्राधान्यं ददन्ति स्म। अन्यत्र वैदिक शिक्षायाः उद्देश्यं किं? वैदिक शिक्षायाः उद्देश्यं भवति ईश्वर भक्ति भावनायाः विकासः, ज्ञानस्य विकासः, व्यक्तित्व निर्माणं, सामाजिक कौशलानां विकासः, शारीरिक विकासः, जीविका उपार्जनं कौशलस्य विकासः, नैतिक विकासः, आध्यात्मिक विकासः, चारित्रिक विकासः, नागरिकानां सामाजिक कर्तव्यानां निर्वहनं, सामाजिक सुखस्य कौशलस्य च उन्नति, राष्ट्र संस्कृतेः संरक्षणं, संचरणं च इत्यादि आसन्। वैदिक शिक्षायाः अर्थद्वयं वर्तते, संकुचित अर्थ, व्यापक अर्थ। संकुचित अर्थ भवति बालकानां गृहे एव शिक्षा दीयते स्म। व्यापक अर्थ भवति गुरुकुले बालकान् शिक्षा दीयते स्म। वैदिक काले केचन संस्काराः क्रियन्ते, यथा विद्यारम्भ संस्कारः, उपनयन संस्कारः, समावर्तन संस्कारश्च। विद्यारम्भ संस्कारः प्राथमिक शिक्षा प्रारम्भे एव भवति। विद्वांसः अस्य नाम अक्षरस्वीकरणम् इति शब्दस्य प्रयोगं कृतः वर्तन्ते। डॉक्टर वेदमित्र महोदय मते अयं संस्कारः 5 वर्ष आयुतः भवति। सर्वे जातीनां बालकानां कृते एतत् व्यवस्था आसीत्। उपनयन संस्कारः प्रारंभिक शिक्षायाः पश्चात् उपनयन संस्कारकाल जायते स्म। स तु विविधः भवति स्म। विविधानां वर्णानां कृते व्यवस्था। ब्राह्मणस्य कृते गर्भाधानात् 8म वर्ष, क्षत्रियस्य कृते 11तम वर्षः, वैश्यस्य कृते 12 वर्ष अस्ति। उपनयन संस्कारस्य सम्पादनं विविधासु ऋतुषु वर्तते प्रस्तावितम्। उपनयनं तु द्वितीय जन्मं जातस्य इति मन्यते स्म। उपनयनं शब्दस्य अर्थ गुरः
समीपम आनयनम, अर्थात गृह समीप आनयनम। उपनयस्य अर्थ न केवलं गृह सकाशे नयनम अपि तु ब्रह्म ज्ञानाय सकाशे अपि नयनम इति भावः। समावर्तन संस्कारः। माणवकः आचार्यस्य सन्निधौ 10 वर्षाणि 12 वर्षाणि 14 वर्षाणि विद्यार्जनं परिसमाप्य गृहस्थाश्रमे प्रवेशाय समुद्युता भवति स्म। पाठ्यक्रमः नाम शिक्षणप्रक्रियायाः आधारस्तम्भः। शिक्षण उद्देश्यानां पूर्तौ पाठ्यक्रमः एव सहायकरूपेण तिष्ठति। वैदिकशिक्षायाः पाठ्यक्रमः अतीव समृद्धौ विधिश्च गुरुकुलस्याः आचार्याः सम्यक् रूपेण ज्ञानस्य गौरवं जानति स्म। यत् ज्ञानं तु अनन्तं वर्तते। आचार्याः यं विषयं ज्ञातुं जानन्ति स्म तं विषयं ते स्वशिष्येभ्यः वदन्ति स्म। वस्तुतः वैदिक वाङ्मयस्य विस्तारः एव तत्कालिकं पाठ्यक्रमः सूच्यते। वैदिक शिक्षायाः प्रकाराः द्वयं वर्तते, अपरा विद्या, परा विद्या। अपरा विद्या मध्ये भाषा, व्याकरणम्, अंकशास्त्रं, कृषि, पशुपालनं, संगीत एवं नृत्यं, कलाकौशलम्, अर्थशास्त्रं, राजनीतिशास्त्रं, भूगर्भशास्त्रं, प्राणिशास्त्रं, सर्पविद्या, तर्कविद्या, ज्योतिर्विज्ञान, आयुर्विज्ञान, व्यायामं, गुरूणां सेवा च आदि विषय वर्णितमस्ति। पराविद्या अंतर्गतं वैदिक साहित्यं, धर्मशास्त्रं, नीतिशास्त्रस्य अध्ययनम्, इन्द्रियनिग्रहं, धर्मानुकूल आचरणम्, ईश्वरभक्ति, संध्यावन्दनं, यज्ञादिक्रियाणां प्रशिक्षणं च आदि अंतर्गतं भवति। वैदिक शिक्षायाः शिक्षणविधयः। वैदिक शिक्षायाः केचन शिक्षणविधयः सन्ति, यथा श्रवणं, चिन्तनं, ध्यानं, आवृत्ति, निधिध्यासन, आलोचना, पर्यालोचना, उच्चारणं, प्रश्नोत्तर विधि, तर्क विधि आदि। वैदिक शिक्षायाः नियमः। ब्रह्मचर्य पालनं, समय पालनं, गुरूणाम् आज्ञा पालनं, प्रतिदिनं स्वाध्यायः, संध्यावन्दनं। गुरुशिष्य संबंधः। वैदिक कालीन शिक्षायां गुरुशिष्य संबंधः पिता पुत्रवत् आसीत्। वैदिक कालीन शिक्षायां परीक्षा पद्धति मौखिक आधारेण भवति स्म। नित्यं मौखिक परीक्षा भवन्ति स्म। द्वितीय पाठस्य पठनात् पूर्वं पाठस्य मौखिक परीक्षा कृता वर्तते। वैदिक शिक्षायाः अनुशासनं। गुरुकुले छात्राः पितापुत्रवत् वसन्ति स्म, अतः छात्राः स्व अनुशासिताः आसन्। दण्डः केवलं छात्रेभ्यः प्रायश्चित्तरूपेण दत्तः आसीत्। तत्र आत्मानुशासनस्य अभ्यासः आसीत्। छात्राः शिक्षकस्य प्रति आज्ञाकारी वशीभूताः च आसन्। वैदिक शिक्षायां कक्षानायकीयपद्धतिः आसीत्। तत्र स्त्री शिक्षा अर्थात वैदिक शिक्षायां स्त्री शिक्षा उपरि अधिकं बलं न दीयते स्म। वैदिककालीन शिक्षा प्रणाल्याः केचन गुणाः सन्ति, यथा निःशुल्क शिक्षा, शिक्षायाः व्यापक अर्थ, शिक्षायाः व्यापक उद्देश्यानि, व्यापक पाठ्यचर्या, विशिष्टीकरणम्, उत्तम शिक्षण विधि, उत्तम शिक्षण प्रणाली, अनुशासित जीवनम, गुरु शिष्य संबंधः, उत्तम वातावरणम् एवं संस्कारः। वैदिककालीन शिक्षायाः मुख्य शिक्षण केन्द्राणि केचन वर्तन्ते, यथा तक्षशिला, पाटलिपुत्र, मिथिला, धार, कन्नौज, नासिक, कर्णाटक आदि च आदि।